अथ 32 कर्कराशेः पुष्यनक्षत्रस्य प्रथमचरणम्। शिव उवाच पापेनैव जायते व्याधिः पापेनैवासुतो भवेत् पापेन जायते मूर्खः पापेनैव दरिद्रता पूर्वजन्मकृतं यत्तु पापं वा पुण्यमेव वा इह जन्मनि भो देवी भुज्यते सर्वदेहिभिः। पुण्येन जायते विद्या पुण्येन जायते सुतः पुण्येन सुन्दरी नारी पुण्येन लभते श्रियम्। अताथ सम्प्रवक्ष्यामि पुष्यनक्षत्रजं फलम् तत्सर्वं शृणु मे देवी यत्कृतं पूर्वजन्मनि। मध्यदेशे वरारोहे धनाढ्यो वल्लभो वसत् हंसकेतुरिति ख्यातो भार्या तस्य तु केकयी। बहवो वृषभास्तस्य महिष्योगास्तथा प्रिये धर्मकर्मरतः शूद्रो विक्रयोगो वृषाधिकम्। घृततक्रे वरारोहे विक्रयः कुरुते सदा एको वैश्यो धनाढ्यो वै तस्य मित्रं तदाभवत्। महाप्रीतिस्तयोर्जाता बहुवर्षप्रमाणतः एकदा तु निशायां वै शूद्रेण वणिकः प्रिये सुप्तो रत्नादिलोभेन कुठारेण तदा हतः। द्रव्यं सर्वं गृहीतं तु भूमिमध्ये तथा धृतम् तन्मध्ये तु षडंशस्य व्ययं कुर्यात् दिने दिने। बहुवर्षगते काले शूद्रो मृत्युवशो भवेत् पातयामास घोरे तं यमदूतो यमाज्ञया 60 वर्षसहस्राणि भुक्त्वा नरकयातनां। ततो जातो महादेवी राक्षसो गहने वने पुनः शृगालयोनिं च मानुषो ह्यभवत् पुनः। धनधान्यसमायुक्तो भार्या जाता तु या पुरा वन्द्या रोगसमायुक्ता कन्यका चैव जायते तस्य रोगो भवत्पश्चात् विविधश्च वयोन्तरे। पूर्वजन्मनि भो देवी मित्रं च निहतं यतः तत्पापेन च भो देवी पुत्रो नैवोपजायते महिषी पुत्रगाता च कम्परोगः प्रजायते। तस्य शान्तिं प्रवक्ष्यामि शृणु देवी शुशोभने। षडंशं वै ततो दानं विदुषे ब्राह्मणाय च गां तथा महिषीं दद्यात् विधिवद् भोजयेद्विजान्। गायत्री जातवेदाभ्यां 2 लक्षं च जपं ततः कुण्डे त्रिकोणके चैव होमं वै कारयेत् ततः। जपस्यैव दशांशेन हवनादिकमाचरेत् ततो वै प्रतिमां कुर्यात् वैश्यस्यैव विधानतः। 12 फलेनैव सुवर्णस्य विशेषतः पूजयेत् पूर्वजैर्मन्त्रैः ततो विप्राय दापयेत्। एवं कृतेन सन्देहो पुत्रो भवति नान्यथा सर्वे रोगा क्षयं यान्ति नात्र कार्या विचारणा इति 32